अथ श्रीराघवेन्द्रस्तोत्रम्। ॐ श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ती पूर्वोत्तरामिततरङ्गचरत्सुहंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेशभेदगुणपूर्तिजगत्सु सत्त्वनीचोच्चभावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्रवाग्देवता सरितमु विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्चध्वजभक्तिमद्भ्यः अघाद्रिसम्भेदनदृष्टिवज्रः क्षमासुरेन्द्रोऽवतु माम् सदाजम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखकूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेषु दुरत्यजोपप्लवसिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परित्येज महाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाठमादीन् दत्त्वा शरीरोत्थसमस्तदोषान् भक्तासनो व्याद्गुरुराघवेन्द्रः। यत्त्वादोदकसञ्चयः सुरनदीमुख्यापदासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः।